यथा यथम राशिस्थानतेषु सत्सु शुभना हे पाहिजे का तुम्हाला एवं गुणविशेषण विशिष्टायां पुण्यतिथौ नाही ना पुण्यतिथौ मम आत्मनः श्रुति स्मृति पुराणोक्तफल प्राप्त्यर्थं श्री परमेश्वर प्रीत्यर्थं प्राचीनावीति अपसव्यम् वासिष्ठगोत्रायाः अश्विनी प्रीतायाः प्रीतत्वनिवृत्त्या उत्तमलोकप्राप्त्यर्थं मात्रादेः परलोकोपकारकाणि पूर्वसंकल्पितानि दशदानानि निष्क्रियद्रव्यद्वारा करिष्ये। ते सुट्टे पैसे घ्या, सुट्टे पैसे घेऊन एक एक नाणं घेऊन जेव्हा सोडतो आपण तेव्हा सगळं तामणामध्ये सोडायचं। हां गोभूतिल हिरण्याज्य वासुधान्य गुडानि च रौप्यं लवणमित्याहुः दशदानान्यनुक्रमात् गोप्रदानं यज्ञसाधनभूताया विश्वस्या गौगनाशने विश्वरूपधरो देवः प्रियताम् अनयागवा इदं निष्क्रियद्रव्यद्वारा सवत्सगोप्रदानम् अधिकारिणे आचार्याय तुभ्यमहं सम्प्रददे। भूमिदानं सर्वेषामाश्रया भूमिर्वराहेण समुद्रता अनन्तदस्य फलदा अतशान्तिं प्रयच्छ मे इदं भूमिदानं ब्राह्मणाय तुभ्यमहं सम्प्रददे परमेश्वरः प्रीयतां। सव्यकरा तिलदानं हर्षे गोत्रसम्मुता काश्यपस्य तिलासुताः तेषा तस्मादेषा प्रदानेन सर्वपापं व्यपोहतु। इदं तिलदानं ब्राह्मणाय तुभ्यमहं सम्प्रददे परमेश्वरः प्रीयतां। हिरण्यगर्भगर्भस्थं हेमबीजं विभावसोः अनन्तपुण्यफलदं ददशान्तिं प्रयच्छ मे इदं हिरण्यदानं ब्राह्मणाय तुभ्यमहं सम्प्रददे परमेश्वरः प्रीयताम्। आज्यदानं कामधेनो समुद्भूतं सर्वक्रतुषि संस्थितं देवानामाज्यमाहार अतशान्तिं प्रयच्छ मे इदं आज्यदानं ब्राह्मणाय तुभ्यमहं सम्प्रददे परमेश्वरः प्रीयताम्। शीतवातोष्णसन्द्रानं लज्जाया रक्षणं वरं देहालङ्करणं वस्त्रम् अतशान्तिं प्रयच्छ मे इदं वस्त्रदानं ब्राह्मणाय तुभ्यमहं सम्प्रददे परमेश्वरः प्रीयताम्। धान्यदानं सर्वदेवमयं धान्यं सर्वोत्पत्तिकरं महत् प्राणिनां जीवनोत्पाय ततशान्तिं प्रयच्छ मे इदं धान्यदानं ब्राह्मणाय तुभ्यमहं सम्प्रददे परमेश्वरः प्रीयताम्। गुडदानं गुडमिक्षुरसोद्भूतं मन्त्राणां प्रणवो यथा दानेनानेन चैतस्य परालक्ष्मी स्थिरा गृहे इदं गुडदानं ब्राह्मणाय तुभ्यमहं सम्प्रददे परमेश्वरः प्रीयताम्। रौप्यदानं प्रीतिर्यतः पितॄणां च विष्णुशङ्करयोः सदा शिवनेत्रोद्भवं रूप्य मतशान्तिं प्रयच्छ मे इदं रौप्यदानं ब्राह्मणाय तुभ्यमहं सम्प्रददे परमेश्वरः प्रीयताम्। लवणदानं यस्मादन्नरसाः सर्वे नोत्कृष्टा लवणं विना शम्भोः प्रीतिकरं यस्मात् ततशान्तिं प्रयच्छ मे इदं लवणदानं ब्राह्मणाय तुभ्यमहं सम्प्रददे परमेश्वरः प्रीयताम्। अनेन दशदानाख्येन कर्मणा प्रेतोद्धर्ता महाविष्णुः प्रीयतां। नमः तत्सत् श्रीकृष्णार्पणमस्तु। अथाष्टदानानि आचम्य केशवाय नमः, नारायणाय नमः, माधवाय नमः, गोविन्दाय नमः। प्राचीनावीति अपसव्यं वासिष्ठगोत्रायाः अश्विनी प्रेतायाः मात्रादेः परलोके तत्तद्दान कल्पोक्तफलवाप्तये अष्टदानानि करिष्ये। सव्य करायचं। अन्नमेव यतो आमान्नदानम् अन्नमेव यतो लक्ष्मीरन्नमेव जनार्दनः अन्नं ब्रह्माखिलत्राणमस्तु जन्मनि जन्मनि इदं आमान्नदानं ब्राह्मणाय तुभ्यमहं सम्प्रददे परमेश्वरः प्रीयताम्। उदकुम्भदानं परिपूर्णो घटश्चायं देवनेत्रयमो यतः प्रीयतां धर्मराजस्तु दानेन पुण्यदः इदम् उदकुम्भदानं ब्राह्मणाय तुभ्यमहं सम्प्रददे परमेश्वरः प्रीयताम्। गोप्रदानं यज्ञसाधनभूताया विश्वस्य गौगनाशने विश्वरूपधरो देव प्रीयताम् अनयागवान् सोड इदं ब्राह्मणाय तुभ्यमहं सम्प्रददे परमेश्वरः प्रीयताम्। वस्त्रदानं शीतवातोष्णसन्द्रानं लज्जाया रक्षणं वरं देहालङ्करणं वस्त्रं ततशान्तिं प्रयच्छ मे इदं वस्त्रदानं ब्राह्मणाय तुभ्यमहं सम्प्रददे परमेश्वरः प्रीयताम्। वस्त्रदान झालं ना? वस्त्रदान झालं ना? हां। भूमिदानं सर्वेषामाश्रया भूमिर्वराहेण समुद्रता अनन्तदस्य फलदा ततशान्तिं प्रयच्छ मे इदं भूमिदानं ब्राह्मणाय तुभ्यमहं सम्प्रददे परमेश्वरः प्रीयताम्। शय्यादानं यथा न कृष्णशयनं शून्यं सागरजातया शय्यै तस्याप्यशून्यास्तु तथा जन्मनि जन्मनि इदं शय्यादानं ब्राह्मणाय तुभ्यमहं सम्प्रददे परमेश्वरः प्रीयताम्। छत्रदानं इहा मुत्रातपत्रानं कुरु मे केशव प्रभो छत्रत्वं प्रीतये दत्तं तस्यास्तु च सदा शुभम् इदं छत्रदानं ब्राह्मणाय तुभ्यमहं सम्प्रददे परमेश्वरः प्रीयताम्। आसनदानं त्रिलोकीनाथ देवेश सर्वभूतकृपानिधे आसनेन च तुष्यस्व प्रयच्छतस्य वाञ्छितम् इदम् आसनदानं ब्राह्मणाय तुभ्यमहं सम्प्रददे परमेश्वरः प्रीयताम्।
तिलदानं महर्षे गोत्रसम्भूता काश्यपस्य तिलासमृताः तस्मादेषा प्रदानेन तस्य पापं व्यपोहतु इदं तिलदानं ब्राह्मणाय तुभ्यमहं संव्रतते परमेश्वरः प्रीयताम् अनेन अष्टदानाख्येन कर्मणा अथाष्टदानाख्येन कर्मणा भगवान् श्री पापापहार्ता श्री महाविष्णुः प्रीयताम् स आचम्य केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः अपसव्यं वासिष्ठगोत्रायाः अश्विनीप्रेतायाः प्रेतत्वनिवृत्त्या उत्तमलोकप्राप्त्यर्थं प्रेतस्य उत्तमलोकप्राप्त्यर्थं परलोके तत्तद्दानकल्पोक्तफलवाप्तये 14 उपदानानि करिष्ये सव्यम् आमान्नदानम् अन्नमेव यतो लक्ष्मीरन्नमेव जनार्दनः अन्नं ब्रह्माखिलत्राणमस्तु जन्मनि जन्मनि इदम् आमान्नदानं ब्राह्मणाय तुभ्यमहं सम्प्रदते परमेश्वरः प्रीयताम् उदकुम्भदानम् वारिपूर्णो घटश्चायं देवत्रयमयो यतः प्रीयतां धर्मराजस्तु दानेन पुण्यदः इदम् उदकुम्भदानं ब्राह्मणाय तुभ्यमहं सम्प्रदते परमेश्वरः प्रीयताम् उपानहदानम् उपानहं प्रदास्यामि कण्टकादि निवारणे सर्वमार्गेषु सुखदे अतश्चान्तिं प्रयच्छ मे इदम् उपानहदानं ब्राह्मणाय तुभ्यमहं सम्प्रदते चप्पल इदं ब्राह्मणाय तुभ्यमहं सम्प्रदते परमेश्वरः प्रीयताम् कमण्डलुदानं त्रिलोकीनाथदेवेश सर्वभूतकृपानिधे उदपात्रेण सन्तुष्टः प्रयच्छतस्य वाञ्छितम् इदं कमण्डलुदानं ब्राह्मणाय तुभ्यमहं सम्प्रदते परमेश्वरः प्रीयताम् पुनः इदं छत्रदानम् आयते पुनः छत्रदानम् इहामुद्रातपत्राणं कुरु मे केशव प्रभो छत्रत्वं प्रीतये दत्तं तस्यास्तु च सदा शुभम् इदं छत्रदानं ब्राह्मणाय तुभ्यमहं सम्प्रदते परमेश्वरः प्रीयताम् वस्त्रदानं शीतवातोष्णन्द्राणं लज्जाया रक्षणपरं देहालङ्करणं वस्त्रवतशान्तिं प्रयच्छ मे इदं वस्त्रदानं ब्राह्मणाय तुभ्यमहं सम्प्रदते परमेश्वरः प्रीयताम् परमेश्वरः प्रीयताम् झालं वस्त्र झालं ना यष्टिदानं काठी त्रिलोकीनाथ देवेश सर्वभूतकृपानिधे यष्टिदाने अनेन यष्टिदानेन प्रयच्छतस्य वाञ्छितम् इदं यष्टिदानं ब्राह्मणाय तुभ्यमहं सम्प्रदते परमेश्वरः प्रीयताम् ज्ञानाज्ञानकृतं पापं लोहदण्डदानं ज्ञानाज्ञानकृतं पापं तथा लोभात् कृतं चिरात् लोहदण्डप्रदानेन सर्वपापं व्यपोहतु इदं लोहदण्डदानं ब्राह्मणाय तुभ्यमहं सम्प्रदते परमेश्वरः प्रीयताम् अग्निष्टिका काडिपेटी त्रिलोकीनाथदेवेश सर्वभूतकृपानिधे अग्निष्टिका प्रदानेन प्रयच्छतस्य वाञ्छितम् इदम् अग्निष्टिकादानं ब्राह्मणाय तुभ्यमहं सम्प्रदते परमेश्वरः प्रीयताम् दीपदानं दीपोज्ञानप्रदो नित्यं देवतानां प्रियः सदा दानेनास्य भवेत् सौख्यं शान्तिस्तद्वाञ्छितं फलम् इदं दीपदानं ब्राह्मणाय तुभ्यमहं सम्प्रदते परमेश्वरः प्रीयताम् महर्षे गोत्रसम्भूता तिलदानं महर्षे गोत्रसम्भूता काश्यपस्य तिलासृताः तस्मादेषा प्रदानेन सर्वपापं व्यपोहतु इदं तिलदानं ब्राह्मणाय तुभ्यमहं सम्प्रदते परमेश्वरः प्रीयताम् ताम्बूलदानं सोपस्करञ्च ताम्बूलं सर्वदा मङ्गलप्रियं प्रियंचैव तु देवानां सौगंध्यं वदनेस्तु वै तयार करून घ्यायचं नुसतं तांबूल दिला तरी काही प्रश्न नाही इदं तांबूलदानं ब्राह्मणाय तुभ्यमहं सम्प्रदते पण तांबूल हा तयारच असतो म्हणजे साहित्य द्यायचं की नाही साहित्य नाही तांबूल द्यायचं खायला ब्राह्मणाय तुभ्यमहं सम्प्रदते परमेश्वरः प्रीयताम् दोन्ही दिले तरी चालेल शेवटी खाणारच आहे ते काही तांबूलाचा असा डबा देतात काही ते नाही का पानाचा डबा नसतो झालं तांबूल तांबूलदानं सोपस्करंच तांबूलं सर्वदा हे झालं ना झालं चंदनदानं चंदनस्य प्रदानेन त्रिलोकीनाथदेवेश सर्वभूतकृपानिधे चंदनस्य प्रदानेन प्रयच्छतस्य वाञ्छितम् इदं चंदनदानं ब्राह्मणाय तुभ्यमहं सम्प्रदते परमेश्वरः प्रीयताम् पुष्पमालादानं पुष्पमाला त्रिलोकीनाथदेवेश सर्वभूतकृपानिधे पुष्पमाला प्रदानेन प्रयच्छतस्य वाञ्छितम् इदं
पुष्पमालादानं ब्राह्मणाय पुष्पमालादानं ब्राह्मणाय तुभ्यमहं सम्प्रदते परमेश्वरः प्रीयताम् आचम्य इति चतुर्दश उपदानानि गोविन्दाय नमः एकसुण्ड एक सिद्धस्थाली दानम इमां पायस पूर्णाय स्थाली घृतजलादिभिः दद्यात् सम्पत्तिपात्रं स्यात् ततः पाहि महेश्वर इदं सिद्धस्थाली दानं ब्राह्मणाय तुभ्यमहं सम्प्रदते परमेश्वरः प्रीयतां पातेल हाँ ऊर्णादानम् ऊर्णावस्त्रं चारुचित्रं देवानां प्रीतिवर्धनं सुखस्पर्शकरं यस्मात् ततः शान्तिं प्रयच्छमे इदम् ऊर्णादानम् इति ऊर्ण लोकर ऊर्णादानं ब्राह्मणाय तुभ्यमहं सम्प्रदते परमेश्वरः प्रीयतां व्यजनदानं व्यजनं वायुदैवत्यं ग्रीष्मकाले सुखप्रदम् अस्य प्रदानात् सकलाः सन्तु तस्य मनोरथाः इदं व्यजनदानं ब्राह्मणाय तुभ्यमहं सम्प्रदते परमेश्वरः प्रीयताम् तिलपात्रदानं पित्रादेः जन्मभृति मरणान्तं कृत्त नानाविध पाप प्रशमनार्थं तिलपात्रदानं करिष्ये तिलाः पुण्याः पवित्राश्च तिलाः सर्वकराः स्मृताः शुक्ला वा यदि वा कृष्णा ऋषिगोत्रसमुद्भवाः यानि कानि च पापानि ब्रह्महत्या समानि च तिलपात्रप्रदानेन तस्य पापं व्यपोहतु इदं तिलपात्रदानं ब्राह्मणाय तुभ्यमहं सम्प्रदते परमेश्वरः प्रीयताम् आचम्य केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः मम मातुः अपसव्यकरा वासिष्ठगोत्रायाः अश्विनी प्रेतायाः मम पितुः मनोवाक्काय कर्मभिरा जन्मोपार्जित पापापनोदन कामोहम इमां कृष्णां पापधेनुं यथाशक्ति सोपस्करां रुद्रदैवत्यां गोत्राय रमणे ब्राह्मणाय तुभ्यमहं सम्प्रदते परमेश्वरः प्रीयतां सोडपणे पापधेनुदानं करिष्ये उत्क्रांतिधेनु सगळे संकल्प करू आधी अद्य पूर्वोच्चरित वर्तमान एवं नवजेन विशिष्टायां पुण्यतिथौ वासिष्ठगोत्रायाः अश्विनी प्रेतायाः मम मातुः उत्तमलोकप्राप्त्यर्थं मम मातुः सुखेन प्राणोत्क्रमण प्रतिबंधक निष्कृति जनित सकल पापक्षय द्वारा सुखेन प्राणोत्क्रमण सिद्ध्यर्थम उत्क्रांतिधेनुदानं करिष्ये वैतरणी धेनुदानं वासिष्ठगोत्रायाः अश्विनी प्रेतायाः मम मातुः इकडे यमद्वारस्थित वैतरण्याख्यन नद्युत्तर उद्यत्तरणार्थम इमां कृष्णां गां सवत्सां यम प्रतिमा युक्तां कृष्णवस्त्रयुगच्छन्नां सप्तधान्ययुतां रक्तमाल्याद्यलङ्कृतां यथाशक्ति स्वर्णशृङ्गाद्युपस्करोपेतां कार्पासद्रोणशिखरां रुद्रदैवत्यां वैतरणिधेनुदानं करिष्ये ऋणधेनुदानं मम मातुः ऐहिका मुष्मिक सप्तजन्मार्जित ऋणपातक पातकापकरणार्थं गोदानं ऋणधेनुदानं करिष्ये मोक्षधेनुदानं मम मातुः समस्तपापक्षय पूर्वक संसार मोक्षवाप्तिकामः श्री पापापः महाविष्णुप्रीत्यर्थं प्रीतिकामश्च इमां मोक्षधेनुं दानं च करिष्ये आता पाणी सोडा आजन्मोपार्जितं पापं सव्याने आजन्मोपार्जितं पापं मनोवाक्याय कर्मभिः तत् पैसे तत्सर्वं नाशमायान्तु पापधेनुप्रदानतः इदं पापधेनुदानं ब्राह्मणाय तुभ्यमहं सम्प्रदते परमेश्वरः प्रीयताम् असुत्क्रांतो प्रवृत्तस्य सुखोत्क्रमण सिद्धये तुभ्यमेना सम्प्रदते धेनुमुत्क्रान्तिसमुद्निकाम् इदम् उत्क्रान्तिदानं ब्राह्मणाय तुभ्यमहं सम्प्रदते परमेश्वरः प्रीयताम् विष्णुरूपद्विजश्रेष्ठ भूदेव गतिपावन तरतुं वैतरणीवस्य कृष्णाङ्गां प्रददाम्यहं धेनुके त्वं प्रतीक्ष्व यमद्वारे महापदे
उत्तितीर्षुरयन् देवी वैतरण्यै नमोस्तुते यमद्वारपथे देवी यमद्वारपथे घोरा वैतरणी नदी तान् तर्तुमस्य यच्छामि कृष्णां वैतरणीं तु गाम् इदं वैतरणी धेनुदानं ब्राह्मणाय तुभ्यमहं संप्रदते परमेश्वरः प्रीयताम् ऋणधेनुदानम् ऐहिकामुष्मिकं यच्च सप्तजन्मार्जितं ऋणं तत्सर्वं शुद्धिमायातु गामेकान् ददतो मम इदं ऋणधेनुदानं ब्राह्मणाय तुभ्यमहं संप्रदते परमेश्वरः प्रीयताम् मोक्षधेनुदानं मोक्षदो वासुदेवस्तु वेदशास्त्रेषु गीयते तत्प्रीतये द्विजाग्र्याय मोक्षधेनुं ददाम्यहम् इदं मोक्षधेनुदानं ब्राह्मणाय तुभ्यमहं संप्रदते परमेश्वरः प्रीयताम्। एक शालग्रामदानं सशैल वनभूचक्रदान सफल समफल फलावाप्तये शालग्रामदानमहं करिष्ये। अपसर्वेन बाणेश्वरा महाकोश निवासेन शक्राद्यै रूपशोभितः शालग्रामप्रदानेन तस्य पापं व्यपोहतु इदं शालग्रामदानं ब्राह्मणाय तुभ्यमहं संप्रदते। मालादानम् 28 संख्याकै रुद्राक्षैर्योजिता मया अर्पिता तवास्ते च गृहाण द्विजसत्तम इदं मालादानं ब्राह्मणाय तुभ्यमहं संप्रदते परमेश्वरः प्रीयताम्। अपसव्यकरा पुस्तकदानं गोदान समफलवाप्ति स्वर्गकाम निवासादि विद्यादानादि कल्पोक्तफलवाप्तये पुस्तकदानं ग्रंथदानं करिष्ये। सर्वविद्या सव्य करायचं सर्वविद्याश्रया यज्ञाः कारणं लिखिताक्षरं पुस्तकस्य प्रदानेन तस्य प्रीणातु भारती इदं ग्रंथदानं ब्राह्मणाय तुभ्यमहं संप्रदते परमेश्वरः प्रीयताम्।